शंवर्णः तन्नो भवत्मध्यमाः तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शीक्षां व्याख्यास्यामः वर्णस्वरः मात्राबलं सामसन्धानः इत्युक्तशिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् संहिताया उपनिषदं व्याख्यास्यामः पंचस्पतिकरणेषु अतिलोकमदिव्यौदिजमदिविद्यमदिप्रजमध्यात्मम् महासगुं गीता इत्यासक्षते सदादिलोकम् पृथिवीपूर्वरूपम् द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्तानम् इत्यदिलोकम् तदादिज्यौदिशम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् इत्यदिज्यौषितम् तदादिविद्यम् आचार्यपूर्वरूपम् अन्तेवावित्तररूपम् विद्यासन्धिः जलजनकम् सन्तानम् इत्यदिविद्यम् तदादिप्रथम् मातापूर्वरूपम् उत्तररूपम् प्रजासन्धिः प्रजननकम् सन्तानम् इत्यदि प्रजाम् तदाध्यात्मम् अतराणुपूर्वरूपम् उत्तराणुरुत्तररूपम् वाक्सन्धिः जिह्वा सन्तानम् इत्यध्यात्मम् इति मामहासंहिताः एवमेदामः गीता व्याख्यादा वेद प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन स्वर्गेण लोकेन छन्दसां वृषभो विश्वरूपः छन्दोऽप्य अद्यमृतात् सम्बभूव अमदस्य देवकारणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमार्याम्बूरि विश्रुवं ब्रह्मण कोशो विमेदयामि हितः सितं मे गोपायाम् आव अन्ते वितन्वानारुर्वाणासीरमात्मनः वासागुंसि मम कामस्य अन्नवाने सर्वदा तदो मे श्रियमामः स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा गणेशानि स्वाहा श्रेयान् पश्यतोषानि स्वाहा धन्वामः प्रविशानि स्वाहा समामः प्रविश स्वाहा तस्मिन् सहस्रसागे पदाहं त्वयि मृगे स्वाहा यदा प्रवतायन्ते यदा मासा अगर्जरम् एवं मां ब्रह्मचारिणः आदरायन्तु सर्वदा स्वाहा यदिवेशोऽसि भ्रमामाहि भ्रमाभद्य स्वाहा भूर्भुवः सुवरिति वाजेतास्तिस्रो व्याहृदयः आसामुखस्नैतां च माघासमस्य प्रवेशयते तद्ब्रह्म आत्मान्यन्या देवताः भूरिति वा अयं लोकः भुवये
इत्यन्तरिक्षम् इत्यंसौ लोकः मह इत्यादित्यः इत्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवैति वायुः वरित्यादित्यः महीयते चन्द्रमसा वाव सर्वाणि ज्योतिगुंसि महीयन्ते भूरिति वारुतः भुवैति सामानि भुवैति यजोगंसि मायते ब्रह्मा ब्रह्मणा वाव सर्वे महीयन्ते भूरिति वै प्राणः भुवैत्यमानः वरिति व्यानः महीत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते तदत्रो व्याहृदयः आयो वेद वेद ब्रह्म सर्वेऽस्मै देवा बलिमहन्ति य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तादृशे येषस्तन इवावलम्पदे योनिः यत्र सौके शान्तो विवर्तते योऽध्यशेषकाले भूरित्यग्नौ प्रतिष्ठति भुवैति वायुः वरित्यादित्ये वैति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पदिः चक्षुष्पदिः स्वार्धपदे विज्ञानपदिः एतत्तदो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राण रामं मन आनन्दं शान्ति समृद्धमृतम् इति प्राचीनयोग्योपास्व दिव्यन्तरिक्षं ज्योतिषो वान्तरदिशा अग्निर्वायुरादित्यचन्द्रमा नक्षत्राणि आपौषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः सक्षस्रोत्रं मनोवाक्तके सर्वमागुं सद्गुष्णावास्ति मज्जा एतदगिरिराजविप्रबोधते पाङ्कं वा इदगुं सर्वम् पाङ्केनैव पान्तकृत्स्पृणोतीति ओमिति ब्रह्म ओमिति यदगुं सर्वो ओमित्येतदनुकृति आत्मभाव्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ते ओम सोमिति शस्त्राणि सगुंसन्ते ओमित्यद्वर्युर्प्रतिगृणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौते ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाह ब्रह्मोपाप्न वानीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिशयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारादितरः तवैति तपो नित्यपौरुषिः स्वाध्याय प्रवचने एवेति नामो मोक्षयः तद्धितमस्तद्धितमः अगं वृक्षस्य रेरिभागेति विष्णङ्गरेरिवा पवित्रो भागिनी ममदमस्मि शरणं समस्सं सुमेधा अमधोषितः वेदानुवचनं मनुजाक्षाद्यों देवासिनमनुशास्ति सत्यं वद कर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय
प्रियङ्कणमागत्य प्रसादन्तम् माव्यहस्येत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् वेदबुधकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यवत्सायकर्माणि तानि सेवितव्यानि लोहितराणि सुदरितानि लोहितराणि एके सहस्रश्रेयो ब्राह्मणाः तेषां त्वया कनेन प्रस्ववितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् प्रिया देयम् संविता देयम् अतयति ते कर्म विचिकित्सा एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता धर्मकामाः स्युः यदा ते तदा तत्र वर्तेताः एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता धर्मकामाः स्युः यदा तेषु वर्तते तदा तेषु वर्तेताः एषा देशः येन उपदेशः एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् तन्नो मित्रः संवरुणः तन्नो भवद्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मवादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मावादे तद्धक्कारमावीत्वक्कारम् ॐ शान्ति शान्ति शान्तिः सहनाववतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः Viष्णु